योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। चन्द्रमा वा अपां पुष्पवान् प्रजावान् पशुमान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। अग्निर्वा अपामायतनम् आयतनवान् भवति। यो अग्नेरायतनं वेद आयतनवान् भवति। आपो वै अग्नि आयतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। वायुर्वा अपामायतनम् आयतनवान् भवति। यो वायोरायतनं वेद आयतनवान् भवति। आपो वै वायु आयतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। असौ तपतमायतनम् आयतनवान् भवति। यो मुष्यतपत आयतनं वेद आयतनवान् भवति। आपो वै मुष्यतपत आयतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। चन्द्रमा वा अपामायतनम् आयतनवान् भवति। यश्चन्द्रमस आयतनं वेद आयतनवान् भवति। चन्द्रमा वा अपामायतनम् आयतनवान् भवति। यश्चन्द्रमस आयतनं वेद आयतनवान् भवति। आपो वै चन्द्रमस आयतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। नक्षत्राणिर्वा अपामायतनम् आयतनवान् भवति। यो नक्षत्राणेरायतनं वेद आयतनवान् भवति। आपो वै नक्षत्राणि आयतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। पर्जन्यस्य अपामायतनम् आयतनवान् भवति। यो पर्जन्यस्य आयतनं वेद आयतनवान् भवति। आपो वै पर्जन्यस्य आयतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। संवत्सरोर्वा अपामायतनम् आयतनवान् भवति। यः संवत्सरस्य आयतनं वेद आयतनवान् भवति। आपो वै संवत्सरस्य आयतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। योऽप्सुनावं प्रतिष्ठितं वेद प्रत्येव तिष्ठति। किं तद्विष्णोर्बलमहंकादीप्ति किं परायणम्। एको यद्धारय देवः रेजति रोदसी उभे। वातादिष्णोर्बलमहंका अक्षरदीप्तिरुच्यते। त्रिपदाधारय देवः यद्विष्णोरेक उत्तमम्। अतनुत्व प्रतनुष्वा बुद्धमाधमसन्धमा। आदित्ये चन्द्रवर्धनं गर्भमो देहि मां पुमान्। इति स्पिक्तिगं सूर्यगतं चन्द्रमसेरसंकृति। वारादां जनयाग्रे गृह्य एको रुद्रमुच्यते। ॐ पुरुषस्य विद्महे सहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्र प्रचोदयात्।
ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ॐ तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो षण्मुख प्रचोदयात्। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुड प्रचोदयात्। ॐ वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात्। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ वज्रनखाय विद्महे तीक्ष्णद्रष्टाय धीमहि तन्नो नारसिंह प्रचोदयात्। ॐ भास्कराय विद्महे महादितिकराय धीमहि तन्नो आदित्य प्रचोदयात्। ॐ वैश्वानराय विद्महे लालीला